विवाहचाङ्गलो विवाहः श्री पुण्डरीकाक्षं सभायाभ्यन्तरस्ति। प्रणवस्य श्री परमात्मा देवता देवी गायत्री छन्दः सरीशुद्ध्यर्थे सर्वकर्मणां प्राणायामे विनियोगः। ॐ भूवं भुवं स्वं महां जनं परं सत्यम्। ॐ नमो भगवते वासुदेवाय। ज्योतिरसोऽमृतं ब्रह्म भूर्भुवः हस्ते अक्षतान् गृहीत्वा मन्त्रमन्त्राङ्गेयुः। ॐ भद्रं कर्णे वेदयामदेव ब्रह्मचेमागवेदाः धीरैरङ्गनिष्ठवागुतनुभिर्वसि महिदेव सञ्जदायुः शतमिनो शरदो वन्ददेवा जत्रामित्राजरसन्तनो नाम्ना पुत्रासो चन्द्रपितरो भवन्ति मानो यारीर्गतर्गतोः अदितिर्धोरदितिरन्तरिक्षमदितिर् माता सपिता सुपुत्रां श्रीदेवादितिः पञ्चजना अदितिर्जातमदितिर्जन्त्वं मादिपुरुषां निरन्तरिक्षमो शान्तिः पदवी शान्तिरापः शान्तिरोदयः शान्तिरन्तयः शान्तिर्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि चतुर्दशा संन्यासे तत्त्वनो अभयं प्रसन्ना शान्तिर्भवति। श्रीमन्महागणाधिपते नमः। लक्ष्मीनारायणाभ्यां नमः। महेश्वराभ्यां नमः। वाणीरण्यकर्माभ्यां नमः। शचीपुरेन्द्राभ्यां नमः। इष्टदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। वासुदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो तीर्थेभ्यो नमः। सर्वेभ्यो ऋषिभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। मातृपितृभ्यो नमः। महामंगलेश्वराय नमः। ओम सुमुखशेषं तस्य कपिलो विकर्णका लम्बोदरस्य विष्णुनाथो विनायका सुमतेश्वरनाथस्य बालचन्द्रो गजानना द्वादशितानामानि अमरेशुन्यादपि नित्यारम्भे एषा पुत्रेषे निरुन्नेता सङ्ग्रामसङ्गलिते शुक्लां देवं शशिवर्णं भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये सर्वविघ्नाय तस्मै गणाधिपते नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके। ओम संकल्प कुर्यात् त्रिविष्णोर्विष्णोर्विष्णो श्रीमद्भगवतो महापुराणपुरुषस्य विष्णोनात्म्याः प्रवर्तमानस्य अद्य हरिब्रह्मणो नित्यप्रार्थे श्रीत्वेत्वारा कल्पमे सप्तमे वैवत्मन्वन्तरे कलियुगे कलिपदं चरणे भरलोके भरत्खण्डे आर्यावर्तान्ते ब्रह्मवर्ते कदेशे पुण्यप्रदेशे मध्यप्रदेशे वन्दिका नाम्नि शालाक्षेत्रे श्रीमहाकालवने हरसिद्धिपीठे च प्राणद्यात्रे वर्तमाने कालयुक्तनाम्नि संवत्सरे मासानां मासोत्तमे मासे पुण्यपवित्रमासे शुक्ले शुक्ले पक्षे शुक्लेलायां सुपुणितो नाम उच्चारि गोत्रोच्चार्य यजमान नाम्निः श्री मधु वरुण पात्रा मधुकुल्या गोत्रोत्पन्न अनुप्रेण मौर्य कश्यप गोत्रोत्पन्न कन्हैया लाल चौपाल कश्यप गोत्रोत्पन्न रोहित सेठिया कश्यप गोत्रोत्पन्न कार्तिक कुमार केतोल कश्यप गोत्रोत्पन्न श्री ओम सनातन गोत्रोत्पन्न धरती गौतम गौतम गोत्रोत्पन्न सुनीता दुग्गल अवलेश गोत्रोत्पन्न काश्यपशी काश्यपती इज्जापती इज्जापती वडगामा वडगामा वशिष्ठ गोत्रोत्पन्न सुब्रत मंडल अग्निशनी अग्निशी गोत्रोत्पन्न अंशुमान ब्रजेश कौशिक गोत्रोत्पन्न मानसी सेनी कम्मा गोत्रोत्पन्न शिवकुमार पाठक भारद्वाज गोत्रोत्पन्न आकाश चिनूभाई पटेल काश्यप गोत्रोत्पन्न स्नेह नीलकंठ होलाम काश्यप गोत्रोत्पन्न मंगेश बेचन प्रसाद गुप्ता कश्यप गोत्रोत्पन्न हंसराज सिंह कश्यप गोत्रोत्पन्न कृतिका रभा चंद्र सरकार अल्लीमन रभा अल्लीमन गोत्रोत्पन्न सायक लाहिडी सांडिल्य गोत्रोत्पन्न सुपिता अधुमन्यु राय मीणा गोत्रोत्पन्न मीनू वाधवा कश्यप गोत्रोत्पन्न अनिटय कर्मकार कश्यप गोत्रोत्पन्न सुपर्णा दास कश्यप गोत्रोत्पन्न जगदीश राम शर्मा कौशल गोत्रोत्पन्न दीप्ति बडोदकर कश्यप गोत्रोत्पन्न प्रेक्षा शरद मालंकर गौतम गोत्रोत्पन्न सकेत फाटतरे कश्यप गोत्रोत्पन्न अर्जुन थाल कश्यप गोत्रोत्पन्न स्वर्णलता शास्त्री कश्यप गोत्रोत्पन्न हेमंत शिपिया गोत्रोत्पन्न पुलस्त गोत्र पंचशाखीय ध्याय शुक्ल यजुर्वेदांतर प्रभाकर भास्कर व्यास पुलस्त गोत्र पंचशाखाध्यायी शुक्ल यजुर वेदांतर्गत मध्यायनी वाजसनी उदीप्त भुयन काश्यप गोत्रोत्पन्न चामर्थी वर्मा वशिष्ठ गोत्रोत्पन्न तुषार राय थाथा पन्ना तुषार राय थाता कश्यप गोत्रोत्पन्न दीप परेश मेहता कश्यप गोत्रोत्पन्न मोनिका साहू सोनवानी गोत्रोत्पन्न सहायक लाहिडी सांडल्य गोत्रोत्पन्न शुभम अरोड़ा कश्यप गोत्रोत्पन्न मनीता महापात्रा भारद्वाज गोत्रोत्पन्न रवि कुमार पाठक भारद्वाज गोत्रोत्पन्न मोहित सिंह सांडिल्य गोत्रोत्पन्न अनुकान्या दोलुई। विलास गोत्र उत्पन्न शिवानी निंबालकार का वशिष्ठ गोत्र उत्पन्न समस्त जजमान कामना मम आत्मना श्रुति स्मृति पुराणोक्ता वेदोक्ता शास्त्रोक्तर पुण्य बल प्राप्त्यर्थम सलोके सभायां राजद्वारे व्यापारे न्यायालये कृषि कार्ये शिक्षा क्षेत्रे सर्वत्र यश विजय लाभादि प्राप्त्यर्थम भगवान महामंगल देवता प्रसन्नता सिद्ध्यर्थेन समस्त जजमान कामना सिद्ध्यर्थेन पंचांग पूजन सहित ब्राह्मण द्वारा लिंगोपरितद्योदन भात पूजन कर्म करिष्ये। ओम जजाकृतो दोरमुदेति देवांसे धीदूरंगमं ज्योति ज्योतिरे गंतन्मे मनः शिव संकल्पमस्तु। देवता ब्राह्मण वर्णं च करिष्ये। ओम सर्वत्रे भूताय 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 अप्रवन्त भूतानि पिशाच सर्वं सर्वेषां रोधेनां पूजाकर्म समारभे। ईश्वराय महाकाय कृपाङ्गधेन ओम भैरवाय नमस्तुभ्यं मनुज्ञादात्मरसी तत्वाजामि ब्रह्मणा वर्धमान सदादाशयन्मानर्भे अयणमानो वरुणे अभूतमान प्रमुखी आपां देवमाय नमः। गन्धाक्षरपाणिं समर्पयामि। गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जले ब्रह्माणो तेन भास्कराय नमः। जमा कुसुम अमोरिं सर्वपापं ओम गणानां त्वा गवामहे प्रियाणां त्वा गवामहे निधीनां त्वा गवामहे ज्ञानापेक्षितानि समर्पयामि मुक्तोपात्रे निधाय। ओम जलं समर्पयामि। ओम पयाः पूजां पयोपनीपयोन्तरिक्षे पयोदाः तदिशा सन्मय्यं मातां धेनुं समर्पणं सर्वेषां परम् पावनं भौर्यलिङ्गान्यं समर्पयामि। भौर्यलिङ्गानाथेन एकतन्त्रेण गन्धाक्षरोत्पाणिं समर्पयामि। मांसोक्ताभिषेकाः ॐ लं नमस्ते गणपते त्वं प्रत्यक्षं तमसि तमे जलं हर्तासि तमे जलं धर्तासि तमे जलं हर्तासि तमे सर्वं खलु ब्रह्मासि त्वं साक्षादात्मासि नित्यं हितं वच्मि सत्यं वच्मि अवतामवतारं सोऽवतारं दासनं दासनं उपाख्यामि शिष्यं वैशादानुवृत्तादुत्तादक्षिणादाचुर्वादाधरादासोमां पाहि पाहि समन्ता त्वं वाङ्मय त्वं चिन्मय त्वमानन्दमय त्वं ब्रह्मयः त्वं सच्चिदानन्दादित्वं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं तत्त्वजाते सर्वं जैतं तत्त्वस्ति सर्वं जलं जलेश्वरी सर्वं जलं दुःखि तापो नरो निरो नमः वाक्पदानि दोनत्रादितनुराधितः त्वं देत्यादितनुं कालत्यादितनुं राधितोचिनित्यं तत्सत्यात्मकानुधान्यनित्यं त्वं ब्रह्मा च विष्णु रुद्रात्मग्नितो वायु तं सूर्यातं चन्द्रमा तं ब्रह्म पूर्वात्रं परादिप्रमुचार्य वर्णादि तदनन्तरं द्वारपत्राः अर्धेन्दुलिखितं दारेण तमकारपरूपम् अकारपत्रपूर्वचार्यां जैसा गणेश गणपति गणपति देवता। ओम गंगणपते नमः। एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदंतं चतुर्हस्तं पाशं धारणं संप्रमदं विक्रालं शक्तिर्विक्तं लम्बोदरं शूर्पकर्णकं उपासं दण्डानुक्तां भक्तां देवं जगत्कारणं जगमादिं एवं जात्योनित्यं सायोगिनां प्राप्यते। नमो गणपते नमः गणपते नमः चन्द्रमोदाय एकदंताय विघ्नाशनाय सिद्धाय नमः मंगलमूर्तये नमः। ओम ह्रीं रंगवर्णाभरणं वर्णरत्नप्रियां चन्द्रामलां मावा रामावा। तां रण्यमातरामां प्राजयन्तीं भागीरथां मधुवर्णां तां योगमैत्र्यां चन्द्रां प्रभातां साजयन्तीं तां तारां तां शरणमां प्रपद्ये लक्ष्मीर्तां ब्रह्मणे आदित्यवर्णो वनस्पत्यो ज्योतिर्वा पश्चाभ्रां दासुमाय लक्ष्मी उपैतुमां सदाय तां नाथां निवारणे वयोपवाचके पुण्यं वासति प्रतिगृहीतं यज्ञोपवीतं परमं पवित्रं प्रजापतिः सहितं पुरस्तादाक्षमग्नं प्रतिक्षमग्नं वैष्णवलं ददात्मनं जलं समर्पयामि। गन्धं वां त्वां गन्धर्वा गणः त्वामिन्द्र त्वां बृहस्पतिः कामोपदे सोमो राजा विद्वांस्मानं सदं वक्षता च सुरश्रेष्ठा मात्रा सुशोभिता मया निवेदिता भक्ता ग्रहण परमेश्वर माल्यादीनि सुगन्धीनि माल्याद्यदीनि प्रभो मया नितानि पूजार्थं पुष्पोऽयं प्रतिगृहीतां सकलोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि। धूपम् आघ्रापयामि, दीपकं दर्शयामि, अमृतमात्रनैवेद्यम् ॐ नाभ्यातिरन्तरिक्षकोटिकोट्योः श्रोत्रादधालोकान् कल्पना प्राणपान्यन्तान् समानम् हस्तप्रक्षालनं समर्पयामि, प्रक्षालनं समर्पयामि, शब्दार्चनं जलं समर्पयामि, करोद्वासनादिभ्य गन्धं समर्पयामि, ताम्बूलभेटदक्षिणं समर्पयामि, कर्पूरनीराजनं पाणिं समर्पयामि। ॐ श्री सुकर्ता सुकर्ता वरदा विनाशी राजायाति सर्वांगी सिंधुरा सिंधुरा कंडे झलके माल मुक्ता वाणी जय देव जय मंगलमूर्ति श्री मंगलमूर्ति सर्वमात्रे मान श्रवणमात्रे मान कामनामूर्ति जय देव रत्नाकाय कमरा चंदनाची कुंकुम जय हीरे साड़ी कुंकुम शोभा दोबारा झंडी नोसोगी करणे गागरिया जय देव लंबोदर पीताम्बरमणिपरबन्धाना तारा चिन्तावक्रान्तत्रिनेना सहस्रामचावणाय जगना अंगाडी बाबा सर्वाणि रक्षा विसर्वरबन्धाना जय देव गुरुगोरं प्रणाम सदा भवं सदा मम परिवार सर्वकाल सर्वदा गणेश जी को ध्यानां समर्पयामि, वाद्यं समर्पयामि, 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 सर्वांगे स्नाने जलं समर्पयामि, सर्वांगे स्नानार्थेन जग्नोपवीतं परमं पुरस्तात् समर्पयामि, दीपकं दर्शयामि, अमृतमात्र नैवेद्यम् ॐ प्राणपानिदानं समानाः हस्तप्रक्षालनं समर्पयामि, प्रक्षालनं। तन्नो भूप्रचोदयात्। नमो नमस्ते पंचदेवाय सुसेताराय सुमंगलाय सुपादाय जतात्माय जलादिनाथाय नमस्ते। पाशपाणि नमस्तुभ्यं समीनायकं यावत् सर्वसमाप्तस्य तावत् भव अनेन प्रियता नमः। सप्तमातृकादेवीनाम् आह्वान स्थापन पूजन कर्म करिष्ये। ओम भूर्भुवः गणेशाय नमः गणेशमावयं स्थापयामि। ओम भूर्भुवः गौर्यै नमः स्थापयामि। ओम भूर्भुवः ब्रह्माय नमः ब्रह्मा स्थापयामि। ओम भूर्भुवः सख्ये नमः सख्यमा स्थापयामि। भूर्भुवः मेधाय नमः मेधमा स्थापयामि। भूर्भुवः सावित्र्यै नमः सावित्र्यमा स्थापयामि। भूर्भुवः विजयाय नमः विजयमा स्थापयामि। भूर्भुवः जयाय नमः जयमा स्थापयामि। भूर्भुवः देवसेनाय नमः देवसेनमा स्थापयामि। भूर्भुवः सुधाय नमः सुधमा स्थापयामि। भूर्भुवः स्वाय नमः भूर्भुवः मातृ नमः मातृमा भूर्भुवः लोकमातृ नमः लोकमातृमा भूर्भुवः धृते नमः धृतिमा भूर्भुवः पुष्ट्यै नमः पुष्टिमा स्थापयामि। भूर्भुवः दुष्टे नमः दुष्टिमा स्थापयामि। भूर्भुवः कुटेभ्यो नमः कुटेभ्यो स्थापयामि। भूर्भुवः श्रिये नमः श्रियमा स्थापयामि। भूर्भुवः लक्ष्मी नमः लक्ष्मीमा स्थापयामि। भूर्भुवः धृत्यै नमः धृतिमा स्थापयामि। भूर्भुवः मेधाय नमः मेधमा स्थापयामि। भूर्भुवः स्वाय नमः भूर्भुवः सुधाय नमः भूर्भुवः सरस्वत्यै नमः सरस्वतीम् आवाहयामि स्थापयामि। वाजीवाद्यं समर्पयामि। हस्तोरार्घ्यं समर्पयामि। समर्पयामि। सर्वाङ्गसूत्राणि समर्पयामि। समर्पयामि। ओम प्रक्षालनं समर्पयामि। प्रक्षालनं समर्पयामि। परमेश्वरी मातृरूपेण संस्था नमस्तस्यै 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 नमो नमः। ओम भगवते महामंगले ध्यानापेक्षाणि समर्पयामि। समर्पयामि। हस्तोरर्घ्यं समर्पयामि। मुख्यात्मजलं समर्पयामि। सर्वांगे जलं समर्पयामि। सर्वांगे स्नानार्थं निवारणे भगवान महामंडलेथा संकल्प कामना सिद्ध्यार्थे भगवान आदित्यादि ग्रह रुद्र देवतानाम् आवाहन स्थापन पूजन कर्म करिष्ये। ओम अग्नेर्धावमानो निवेदनमणो संचारिणं देवो जातो मध्ये सूर्याय नमः। सूर्यम् आवाहन स्थापयामि। पूजाय देवा महादेव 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 जान सिद्ध्याय ब्राह्मणं सोमाय नमः। सोममाताभि भो सोमा स्वागत्यादिकामग्ने नमोदादिवाः होमाय नमः। होमम् आवस्ताय होमाय। तदर्थे सर्वे देवाजितमाननितं बुधाय नमः आप ब्रह्म भूर्भुवः हस्त प्रक्षालनं समर्पयामि, प्रक्षालनं समर्पयामि, एकाचनं जलं समर्पयामि, पुरारे त्रिपुरांतकारे भानोदते भूमि ततो उदच्च गुरु शुक्र शनि राहु केतु सर्वे ग्रहा शांतिकरा भवन्तु। जटवे गलज्ज्वल प्रवाह पावितस्थले गले वलम्बलम्बितां भुजंग तुंगमा डमड्डमड्डमड्डम निनाद वर्णवरवयं चकार चंद तांडवं तनोतु न शिवा शिव। महाकाल महाराज की जय। पूर्वचारित ग्रह गुण गण विजय सुबेलायां सुपुण्यतो समस्त जजमान कामना सिद्ध्यर्थे लिंगोपरि भात पूजन कर्म करिष्ये अन्नपतेन नो देशेन मे उपदेशतुपदे। गावामहे प्रियाणां त्वा प्रियपतिं गावामहे निधीनां त्वा निधिपतिं गावामहे वसोममाहं जाने कृपतमां त्वमजाकृतमां गङ्गणपते स्वाहा। ओम अम्बे अम्बिकं बालिके नमः देशना सतवासुदाङ्गां वीरवादिनमम्बिकाय स्वाहा। ओम आकृणे सावर्तमानो निवेशनमर्वपञ्चायरणे कृतारथेन देवो जातिवनं पश्चान्नां सूर्याय स्वाहा। ओम इमं देवा सपत्नगोस्वदं महातेजत्राय महातेजष्टाय महातेजान् राजेन्द्रियेन्द्रियाय धीमा मुख्या पुत्रा मुख्य पुत्रं सोमोस्माकं ब्राह्मणानुराजं सोमाय स्वाहा। ओम अग्निर्मूलाधिवाः ककुर्वाति वृद्धायम् अपाकुरेता कुशिजनोद्यं भौमाय स्वाहा। ओम हृदयस्वाग्ने प्रतिजन्तभूतेशपुत्रेतामयञ्चास्मिन् सदते अधिकरत्वे देवा यजमानस्य बुधाय स्वाहा। ओम बृहस्पति अधियदर्जो हरियादिमत्युहात्मजने भूजति दक्षपसरित प्रजातस्मान् सूत्रविनन्दे बृहस्पति स्वाहा। ओम अन्नात् परिसुतो रसं ब्रह्मणा व्यापि विचित्रपयाः ओमं प्रजापतिरेतेन नित्यमन्द्रियं पानकु शुक्रमन्दसन्त्रिपयोमृतमधु शुक्राय स्वाहा। तन्नो देवीरवितापोहन्वीताय सञ्चोरविद्रवन्त्रं शनिग्राय स्वाहा। ओम कया नक्षाभुवादुति सदा उदा सखा कया सचिकायत्तं दाहवे स्वाहा। ओम केतुं ग्रहणं न केतवे पे सोमर्जापे ससे। तमुखदव्यातं केतवे स्वाहा। ओम संजाता सहस्राञ्जरुद्रभूम्यम्मा तेषा गुजात्रियोजने उदन्वा संख्या पुत्रा स्वाहा। ओम महाकालेश्वरा स्वाहा।